ॐ श्री गुरुभ्यो नमः हरिः ॐ यस्ते देववरुणगायत्र छन्दाः पाशः तन्त एते नावयजे यस्ते देववरुणत्रिष्टुप् छन्दाः पाशः तन्त एते नावयजे यस्ते देववरुणजगति छन्दाः पाशः तन्त एते नावयजे सोमो वा एतस्य राज्यमादत्ते यो राजा सन्राज्यो वा सोमेन गजते देवसु वा मेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुंसवाः त एवास्मै सवान् प्रगच्छन्ति त एनम् पुनः सुवन्ते राज्याय देवसु राजा भवति ॐ साङ्ग्रहण्येष्ट्यागजते इमाञ्जनतागम् सङ्गृह्णानीति द्वादशारत्नीरशना भवति द्वादशमासा संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रम् भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै ॐ विराजमेव तैराप्त्वा जजमानो वरुन्धे एकादश दशत आलभ्यन्ते एकादशाक्षरा त्रिष्टुपे त्रैष्टुभाः पशवः पशूनेवावरुन्धे वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मान्नानारूपाः पशवः बहुरूपा भवन्ति तस्माद्बहुरूपाः पशवः समृद्ध्यै ॐ ऋतन्त्वा सत्येन परिषिञ्चामीति सारम् परिषिञ्चति सत्यम् त्वत्तेन परिषिञ्चामीति प्रातः अग्निर्वा ऋतम् असावादित्यः सत्यम् अग्निमेव तदादित्येन सारम् परिषिञ्चति अग्निनादित्यम् प्रातः सह यावदहोरात्रे भवतः तावदस्य लोकस्य नार्तिर्नरिष्टिः नान्तो न पर्यन्तोऽस्ति यस्यैवं विदुषो अग्निहोत्रम् जुह्वति य उचैन देवं वेद ॐ नर्य प्रजां मे गोपाय अमृतत्वाय जीवसे जाताञ्जनिष्यमाणाञ्च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय रसमन्नमिहाजुषे अदब्धायोषीततनो अविषन्नः पितुं कृणु शग्रस्य पशून्मे गोपाय द्विपादो ये चतुष्पदः अष्टाशफाश्च य इहाग्ने ये चैकशफा आशुगाः सप्रथसभां मे गोपाय
ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमाजुरुपासताम् अहे बुद्धियमन्त्रम् मे गोपाय यमृषयस्त्रैविदा विदुः ऋचःसामानियजूगुंषि सा हि श्रीरमृता सताम् ॐ तस्माद्वाजपेयजाजीपूतो मेध्यो दक्षिण्यः प्रागुद्रवति सोमग्रहैः अमुमेव तैर्लोकमभिजयति प्रत्यङ्क्षुराग्रहैः इममेव तैर्लोकमभिजयति प्रतिष्ठन्ति सोमग्रहैः यावदेव सत्यम् तेन सूजते वाजसृद्भ्यः सुराग्रहान् हरन्ति अनृतेनैव विषगम् सगम् सृजति हिरण्यपात्रम् मधोः पूर्णम् ददाति मधव्योऽसानीति एकधा ब्रह्मण उपहरति एकधैव यजमान आजुस्तेजो दधाति ॐ आशास्तेजं यजमानोऽसौ आजुराशास्ते सुप्रजास्त्वमाशास्ते सजातवनस्यामाशास्ते उत्तरान् देव यज्यामाशास्ते भूयोह विष्करणमाशास्ते दिव्यन्धामाशास्ते विश्वं प्रियमाशास्ते यदनेन हविषाशास्ते तदस्यात्तदृध्यात् तदस्मै देवारासन्ताम् तदग्निर्देवो देवेभ्यो वनते वयमग्नेर्मानुषाः इष्टम् च वीतम् च उभे च नोद्या वा पृथिवी अगम्हसस्पाताम् इह गतिर्वामस्येदम् च नमो देवेभ्यः ॐ तेन सोऽस्याभीष्टः प्रीतः यत्सभायाम् विजयन्ते तेन सोऽस्याभीष्टः प्रीतः यदा वसथेन्नगम्हरन्ति तेन सोऽस्याभीष्टः प्रीतः तथा अस्य सर्वे प्रीता अभीष्टा आधीयन्ते प्रवसथ वेष्यन्नेवमुपतिष्ठेतैकमेकम् यथा अब्राह्मणाय गृहे वासिने परिदाय गृहानेति तादृगेव तत् पुनरागत्योपतिष्ठते सा भागेयमेवैषान्तत् सा तत ऊर्ध्वारोहत् सा रोहिण्यभवत् तद्रोहिण्यैरोहिणित्वम् रोहिण्यामग्निमादधीता स्व एवैनय्यो नौ प्रतिष्ठितमाधत्ते हृध्नोत्येनेन ॐ त्र्यम्बकं यजामः इत्याह मृत्योर्मुक्षीणमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लीप्सन्ते भूते कृत्वा सजन्ति यथा जनयते वसं करोति तादृगेव तत् एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति
अपःपरिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवा एते एस्माल्लोकाच्छवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्य निर्वपति इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ॐ ऐन्द्राग्नमुपसादितम् सर्वा आभ्यो वा एष देवता आभ्यो जुहोति यो अग्निहोत्रं जुहोति यथा खलु वै धेनुं तीर्थे तर्पयति एवमग्निहोत्री यजमानं तर्पयति तृप्यति प्रजया पशुभिः प्रसुवर्गं लोकं जानाति पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषो अग्निहोत्रं जुह्वति य उचैन देवं वेद ॐ ब्रह्मवादिनो वदन्ति कस्मात्सत्यात् अस्मिन् लोके बहवः कामा इति यत्समानीभ्यो देवता आभ्योऽन्येऽन्ये पशव आलभ्यन्ते अस्मिन्नेव तल्लोके कामान् दधाति तस्मादस्मिन् लोके बहवः कामाः त्रयाणां त्रयाणागं सह वपा जुहोति त्र्यावृतो वै देवाः त्र्यावृत इमे लोकाः येषां लोकानामाप्त्यै येषां लोकानां कृत्यै पर्यग्निकृतानारण्यानुत्सृजन्त्यहिगुंसायै ॐ यदिदं किञ्च य एवं वेद कल्पतेऽस्मै स वा अयं मनुष्येषु यज्ञः सप्तहोत अमुत्र सद्भ्यो देवेभ्यो हव्यं वहति य एवं वेद उपैनं यज्ञो नमति यो वै चतुर्हो तृणान् निदानं वेद निदानवान् भवति अग्निहोत्रं वै दशहोतुर्निदानम् दर्शपूर्णमासौ चतुर्होतुः चातुर्मास्यानि पञ्चहोतुः पशुबन्धः षड्होतुः सौम्यो अध्वरः सप्त होतुः एतद्वै चतुर्होतॄणां निदानम् य एवं वेद निदानवान् भवति ॐ प्रत्येव तिष्ठति ब्रह्मवादिनो वदन्ति दशहोता चतुर्होता पञ्चहोता षड्होता सप्तहोता अथ कस्माच्चतुर्होतार उच्यन्त इति इन्द्रो वै चतुर्होता इन्द्रः खलु वै श्रेष्ठो देवतानामुपदेशनात् य एवमिन्द्रग्निःश्रेष्ठं देवतानामुपदेशनाद्वेद वसिष्ठः समानानाम् भवति तस्माच्छ्रेष्ठमायन्तं प्रथमेनैवानुबुध्यन्ते अयमागन् अयमवासादिति कीर्तिरस्य पूर्वागच्छति जनता मायतः अथो एनं प्रथमेनैवानुबुध्यन्ते
अयमागन् अयमवासादिति ॐ यद्वा इदं किञ्च तत्सर्वं चतुर्होतारः चतुर्होतृभ्योऽधियज्ञो निर्मितः स य एवं विद्वान् विपतेत अहमेव भूयो वेद यश्चतुर्होतॄन् वेदेति स ह्येव भूयो वेद यश्चतुर्होतॄन् वेद यो वै चतुर्होतॄणागं होतॄन् वेद सर्वासु प्रजास्वन्दमत्ति सर्वादिशोऽभिजति ॐ सर्वादिशोऽभिजति प्रजापतिर्वै दशहोतॄणागं होता सोमश्चतुर्होतॄणागं होता अग्निः पञ्चहोतॄणागं होता धाता षड्होतॄणागं होता अर्यमा सप्तहोतॄणागं होता एते वै चतुर्होतॄणागं होतारः तान् य एवं वेद सर्वासु प्रजास्वन्नमत्ति सर्वादिशोऽभिजति ॐ वाग्देवी जुषतामिदगं हविः चक्षुर्देवानां ज्योतिरमृतेऽन्यक्तम् अस्य विज्ञानाय बहुधा निधीयते तस्य सुम्नमशीमहि मानोऽहासीद्विचक्षणम् आरुरिन्नः प्रतीर्यताम् अनन्धाश्चक्षुषा वयम् जीवाज्योतिरशीमहि सुवर्ज्योतिरुतामृतम् श्रोत्रेण भद्रमुत शृण्वन्ति सत्यम् श्रोत्रेण वाचम् बहुधोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वादिश आशृणोमि येन प्राच्या उत दक्षिणा प्रतीच्यै दिश शृण्वन्त्युत्तरात् तदिच्छ्रोत्रम् बहुधोद्यमानम् अरान्न नेमिः परिसर्वम् बभूव ॐ तं काले काल आगते यजते ब्रह्मवादिनो वदन्ति सत्त्वा अध्वर्युः स्यात् यो यतो यज्ञम् प्रयुङ्क्ते तदेनम् प्रतिष्ठापयतीति वाताद्वा अध्वर्युर्यज्ञम् प्रयुङ्क्ते देवा गातु विदो गातुं वित्त्वा गातुमितेत्याह यत एव यज्ञम् प्रयुङ्क्ते तदेनम् प्रतिष्ठापयति प्रतितिष्ठति प्रजजा पशुभिर्यजमानः ॐ सर्वेभ्यस्त्वा देवेभ्य इत्युपरिष्टात् सर्वे वै देवास्त्विषिमन्तो हरस्विनः त्विषिमेवास्मिन् हरो दधाति तस्मादश्वः पशूनां त्विषिमान् हरस्वितमः दिवे त्वान्तरिक्षा गत्वा पृथिव्यै त्वेत्याह एभ्य एवैनल्लोकेभ्यः प्रोक्षति सते त्वाभ्यस्त्वौषधीभ्यस्त्वा विश्वेभ्यस्त्वा भूतेभ्य इत्याह तस्मादश्वमेधयाजिनगम् सर्वाणि भूतान्युपजीवन्ति ब्रह्मवादिनो वदन्ति
यत्प्राजापत्योऽश्वः अथ कस्मादेन मन्याभ्यो देवताभ्योऽपि प्रोक्षतीति अश्वे वै सर्वा देवता अन्वायत्ताः तय्यद्विश्वेभ्यस्त्वा भूतेभ्य इति प्रोक्षति देवता एवास्मिन्नन्वायातयति तस्मादश्वे सर्वा देवता अन्वायत्ताः ॐ प्रजापतिरकामयत महानन्नादस्यामिति स एतावश्वमेधे महिमानावपश्यत् तावगृह्णीत ततो वै स महानन्नादो भवत् यः कामजेत महानन्नादस्यामिति स एतावश्वमेधे महिमानौ गृह्णीत महानेवान्नादो भवति यजमानदेवत्या वै वपा राजा महिमा यद्वपां महिम्नो भयतः परियजति यजमानमेव राज्येनो भयतः परिगृह्णाति पुरस्तात्स्वाहाकारा वा अन्ये देवाः उपरिष्टात्स्वाहाकारा अन्ये ते वा एतेष्व एव मेध्य उभजेव रुध्यन्ते यद्वपां महिम्नो भजतः परियजति तानेवो भजान् प्रीणाति ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तम् सेजोऽवसीद आयच्छं भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्माग्स्तेजस्त्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः ॐ पर्याप्त्या अनन्तराजाज सर्वस्तोमोदिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेना आप्नोति सर्वं जयति ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः